वाम सोममराति यतो निदहाति वेदः सनः परुषु दुर्गाणि विश्वारावेव संधुरितात्यग्निः तामग्निवर्णां तपसाद्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसे नमः अग्ने त्वं वारजानव्यो अस्मान् स्वस्तिभिर्दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान पूर्वे भवातो कागितनयागिशंयोः विश्वादिनो दुर्गः जातवेदः सिन्धुन्ननावादिरितादिवर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविदातनूनाम् पृतनातितकं सहमानमुग्रमग्निकमुहुवेम परमास्ततस्थात् सनः परुषदि दुर्गाणि विश्वाक्षामद्देवो अधिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होतानव्यस्य सत्सि स्वाञ्चाग्ने तनुवं प्रयस्वास्मभ्यं च सौभगमायुधस्व गोभिर्जुष्टमहिजो निषिक्तं दवेन्द्रविष्णुर्धञ्चरेम नागश्च पृष्ठमसंवसानो वैष्णवीं लोके मादयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्।